विवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम्। एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे सर्वादौ प्रमुखाः वार्ताः। हरियाणाराज्ये अद्य सायं स्थगितः भवेत् नैर्वाचनप्रचारम्। राजनाथसिंहस्य महेन्द्रगढे बाढडा इत्यत्र च जनसभे। नूह इत्यत्र राहुल गान्धी कुर्यात् जनसभाम्। गृहमन्त्री अमित शाह अद्य गुजरात यात्रायां 47,400 कोटि रूप्यकाणां विकासपरियोजनानां कुर्यात् शुभारम्भम्। बिहार राज्यस्य नैकेषु क्षेत्रेषु जलौघस्थितिः। जलौघकारणेन 17 जनपदानां 15 लक्षाधिकाः जनाः प्रभाविताः। महिलानां 20-20 क्रिकेट विश्वचषक प्रतियोगिता शारजाह इत्यत्र अद्य प्रभृति आरभते। अद्य बांग्लादेश स्कॉटलैंड दलयोः, पाकिस्तान श्रीलंका दलयोः च मध्ये स्पर्धा। शारदीय नवरात्र पर्व आरभते अद्य प्रभृति। प्रातः कालात् मन्दिरेषु भक्तजनानां सम्मर्दः। प्रथम दिवसे मातुः शैलपुत्र्याः स्वरूपस्य पूजार्चनम्। अथ वार्ताः विस्तृतीकृताः। हरियाणा राज्ये निर्वाचनप्रचारस्य अद्य अन्तिमदिनमस्ति। सकलानामपि प्रमुखदलानां नेतारः सक्रियतया प्रचारे संलग्नाः सन्ति अथ जनसभाः सम्बोधयन्ति। निर्वाचनप्रचारमुद्दिश्य भाजपा इति दलस्य केन्द्रीयनेतारः अथ अनेकेषां राज्यानां मुख्यमन्त्रिणः हरियाणाराज्ये अनुक्रमं जनसभाः समाचरन्ति। अत्र क्रमे केन्द्रीयमन्त्री नितिन गडकरी कैथलस्थले अथ असम राज्यस्य मुख्यमन्त्री हेमंत बिश्व शर्मा अम्बालास्थले जनसभाः सम्बोधयेताम्। तत्रैव भाजपादलस्य वरिष्ठः नेता राजनाथसिंहः महेन्द्रगढ विधानसभासनार्थं प्रचारं कुर्यात्। तत्रैव कांग्रेस दलेनापि राज्यस्य मतदातृणः निजदलसमर्थने आक्रष्टुं राज्ये सर्वात्मना प्रचारः क्रियते। कांग्रेस दलस्य वरिष्ठः नेता राहुल गान्धी अद्य नूहस्थले जनसभां सम्बोधयेत्। एतदतिरिच्य कांग्रेस दलस्य नेता अथ राजस्थानस्य उपमुख्यमन्त्रिणं सचिन पायलट इत्यमुं समेत्य अनेके वरिष्ठप्रचारकाः अद्य अपि राज्ये कांग्रेस दलस्य प्रत्याशिनां समर्थने मतदानार्थं निवेदयेयुः। ध्येयं यत् हरियाणाराज्ये प्रवर्तमानवर्षे कांग्रेस दलं भाजपेति दलमतिरिच्य जेजेपी, INLD, BSP इति संयुति आम आदमी पार्टी इति दलम् अपि निर्वाचनं स्पर्धन्ते। तावत् हरियाणाराज्ये अक्टोबर् मासस्य 5 दिनाङ्के विधानसभायाः 90 आसनेषु मतदानानि अनुष्ठास्यन्ते। निर्वाचनपरिणामः च अक्टोबर् मासस्य 8 दिनाङ्के घोषयिष्यते। प्रधानमंत्री नरेंद्र मोदी गतदिवसे झारखंड प्रवासे आसीत्, यत्र असौ 300,000 कोटि रूप्यकाणां विकासोपायनानां समारम्भं कृतवान्। तत्र प्रधानमंत्री मोदी राज्यस्य झामुमो कांग्रेस इति दलद्वयीयं प्रशासनं प्रबलतया भर्त्सितवान्। झारखंडस्य लुण्ठनार्थं राज्यप्रशासनं दोषी इति निरूप्य असौ झारखंडे जनसाङ्ख्यिकीय परिवर्तनस्य विषयमपि उत्थापितवान्। प्रधानमंत्री नरेंद्र मोदी रोटिका बालिका मृत्तिका इत्येतासां रक्षणाय अपि राज्ये परिवर्तनपरम् उद्घोषवचनं प्रवर्तितवान्। प्रधानमंत्री नरेंद्र मोदी ह्यः झारखंडस्य हजारीबाग जनपदे 80,000 कोटि रूप्यकात्मिकीः महत्वाकांक्षी परियोजनाः प्रवर्तितवान्। एतेन 30 संख्याकानां राज्य केन्द्रशासितप्रदेशानां 49,500 जनपदेषु 5 कोटिभ्यः अधिकाः आदिवासीजनाः लाभान्विताः भवेयुः। एतस्मिन् 63,000 ग्रामाः समाविष्टाः सन्ति। सामाजिकसंरचनायाः, स्वास्थ्यस्य, शिक्षायाः, आजीविकायाः च महत्त्वपूर्णक्षेत्रेषु वर्तमानभेदस्य अपाकरणाय एतेन भृशं साहाय्यम् अवाप्येत इति अनुमीयते। एतदतिरिक्तं प्रधानमन्त्रिणा तावत् 40 एकलव्यविद्यालयानाम् उद्घाटनं कृत्वा 25 संख्याकानां नूतनानां विद्यालयानां शिलान्यासः अपि कृतः।
तेन तत्र अनेक योजनानां प्रवर्तनं विहितं। प्रधानमन्त्रिणा उक्तं यत् तस्य प्रशासनं गान्धीवर्यस्य सिद्धान्तानाम् आधारेण आदिवासी समाजस्य उत्थानं कुर्वदस्ति। आदिवासी विकास के लिए उनका विजन, उनके विचार हमारी पूंजी है। गांधी जी का मानना था कि भारत का विकास तभी हो सकता है जब जनजातीय समाज का तेज विकास हो। मुझे संतोष है कि आज हमारी सरकार आदिवासी उत्थान पर सबसे ज्यादा ध्यान दे रही है। प्रधानमंत्री नरेंद्र मोदी भाजपा इत्येतस्य झारखंडवर्ती कार्यालये अनारतम् अनेकवर्षेभ्यः कार्यरतं कार्यकर्तृवृन्दं रांची इत्यत्रत्ये विमानस्थानके सम्मिलितवान्। तेन कार्यकर्तृवृन्दस्य श्रमस्य भूरिशः प्रशंसा कृता। एतेन सहैव प्रधानमन्त्री अवदत् यत् अस्मदीये दले एवंविधाः श्रमशीलाः समर्पिताः च कार्यकर्तारः सन्ति ये अहर्निशं दलस्य दृढतां सम्पादयन्तः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य द्विदिनात्मिकीं यात्रामुद्दिश्य राजस्थानं गच्छति। राष्ट्रपतिवर्या अद्य उदयपुरे स्थितस्य मोहनलाल सुखाडिया विश्वविद्यालयस्य 32तमे दीक्षान्तसमारोहे सम्मिलिता भवेत्। तत्रैव शुक्रवासरे अर्थात् श्वः राष्ट्रपति पदासीना द्रौपदी मुर्मु माउंट आबू स्थिते प्रजापिता ब्रह्मकुमारी ईश्वरीय विश्वविद्यालयद्वारा आयोजयिष्यमाणे वैश्विकशिखरसम्मेलने सम्मिलिता भविष्यति। ध्येयं यत् एतस्य वैश्विकशिखरसम्मेलनस्य विषयः अस्ति स्वच्छ स्वस्थ समाजाय आध्यात्मिकता। सम्मेलने सहभागानन्तरं राष्ट्रपतिः राजस्थानप्रशासनद्वारा बांसवाड़ा स्थिते मानगढ़ धाम इत्यत्र समायोजयिष्यमाणे आदिगौरवसम्मानसमारोहे अपि सम्मिलिता भविष्यति। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य गुजरात यात्रां कुर्यात्। तत्र सः नैकासां परियोजनानाम् आरम्भं कुर्यात्। अथ नवरात्रपर्वणः गरबा नृत्य कार्यक्रमेषु भागं गृह्णीयात्। सर्वादौ केन्द्रीय गृहमन्त्री गांधीनगर संसदीय क्षेत्रान्तर्गतम् अहमदाबादनगरस्य चाणक्यपुरी क्षेत्रे स्वास्थ्य परीक्षण शिबिरम् उद्घाटयेत्। तदनन्तरं सः स्वस्थ लोकसभाभियानान्तर्गतं गांधीनगरे स्वास्थ्य परीक्षा शिबिरम् उद्घाटयेत्। सहैव सोला सिविल चिकित्सालये दूरपुनर्वासकेन्द्रस्य ध्वनिरोधिकक्षस्य च उद्घाटनं कुर्यात्। अमित शाहः भदजक्षेत्रे नवनिर्मितस्य शाकापणस्य प्रशासनिकप्राथमिकविद्यालयस्य च उद्घाटनं कुर्यात्। तदनन्तरं गृहमन्त्री वाइब्रेंट गुजरात नवरात्रमहोत्सवम् उद्घाटयेत्। केन्द्रीय कार्मिक लोक प्रतिदेवना सेवानिवृत्ति वेतन राज्यमंत्री जितेन्द्र सिंह अद्य मिशन कर्मयोगी इति विषये क्षमता निर्माणेकांक्ष सम्बद्धायाः कार्यशालायाः अध्यक्षतां कुर्यात्। एतस्याः कार्यशालायाः उद्देश्यं भारत प्रशासनस्य विभिन्नमन्त्रालयानां विभागानां च क्षमता निर्माणेकांशस्य भूमिकायाः दृढीकरणमस्ति। कार्यक्रमस्य आयोजनं नवदिल्ल्याः विनयमार्गस्थिते सिविल सेवाधिकारीति संस्थाने भवेत्, यत्र कार्मिक प्रशिक्षण विभागस्य DOPT इत्येतस्य सचिवः, क्षमता निर्माणायोगस्य सदस्यः अथ अन्ये अपि वरिष्ठाधिकारिणः सम्मिलिताः भवेयुः। बिहार राज्यस्य अनेकेषु स्थलेषु जलौघजलं प्रविष्टं। तत्र जलौघकारणेन 17 जनपदेषु निवसन्तः 15 लक्षाधिकजनाः दुष्प्रभाविताः जाताः। तावत् राज्यस्य दरभंगा, सीतामढ़ी, चंपारण, कटिहार, खगड़िया, मधेपुरादिषु स्थलेषु प्रभूतसंख्यायां जनाः जलौघ दुष्प्रभाविताः सन्ति। मार्गेषु अपि जलप्लवस्थितिः अवलोक्यते। आपदा प्रबंधन विभागस्य अनुसारं बुधवासरे अपि वायुसेनायाः उदग्रयानैः साहाय्यकार्यं तत्र सञ्चालितं गतम्। ध्येयं यत् राज्यापत् मोचनबलस्य 17 अथ राष्ट्रियापत्
मोचनबलस्य 16 दलानि तत्र तत्र स्थलेषु सहायताकार्ये संलग्नानि सन्ति। वैदिकाधुनिकयोः परिप्रेक्ष्ये संस्कृतं संस्कृतिः नारी च इत्येतं विषयमवलम्ब्य अनतिचिरमेव अन्ताराष्ट्रीयविदुषीसम्मेलनस्य आयोजनं जातम्। एतदि आयोजनं दिल्लीप्रदेशस्य संस्कृतसंस्कृतिविकाससंस्थानन्यासेन दिल्लीविश्वविद्यालयस्य दक्षिणपरिसरीयेण संस्कृतविभागेन अथ श्रीलालबहादुरशास्त्री राष्ट्रीयसंस्कृतविश्वविद्यालयेन संयुक्ततत्त्वावधाने कृतम्। एतस्मिन् आयोजने मुख्यातिथित्वेन राजस्थानस्य गृहराज्यमन्त्री जवाहर सिंह बेठम इत्यसौ निर्व्यूढवान्। कार्यक्रमस्य अध्यक्षतां श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकः विहितवान्। विशिष्टे कार्यक्रमे अत्र देशविदेशेभ्यः सार्धैकशतसङ्ख्यातः अपि अधिकानि शोधपत्राणि प्रस्तुतानि अभवत्। महिलानां T20 क्रिकेट विश्वचषक प्रतियोगिता अद्य प्रभृति आरभते। दुबई शारजाह नगरयोः एताः स्पर्धाः भवेयुः। एतस्यां प्रतियोगितायां 10 दलानि भागं गृह्णन्ति, यानि द्वयोः समूहयोः विभक्तानि सन्ति। भारतेन सह पाकिस्तान, न्यूजीलैंड, श्रीलंका, ऑस्ट्रेलिया इत्येतेषां महिलानां दलानि एकस्मिन् समूहे सन्ति। द्वितीयसमूहे दक्षिण अफ्रीका, इंग्लैंड, वेस्ट इंडीज, बांग्लादेश, स्कॉटलैंड इत्येतानि दलानि सन्ति। महिलानां T20 क्रिकेट विश्वचषक प्रतियोगितायाः प्रथमा स्पर्धा अद्य बांग्लादेशदलस्य स्कॉटलैंड देशस्य च महिलादलयोः मध्ये जायेत। मातुः दुर्गायाः उपासनापरं नवदिनात्मकं शारदीयनवरात्रपर्व अद्य प्रभृति आरभते। अद्य प्रातः कालादेव मातुः दुर्गायाः पूजार्थं मन्दिरेषु श्रद्धालूनां सागरः दृश्यते। नवरात्रस्य प्रथमे दिवसे देव्याः दुर्गायाः शैलपुत्रीत्वेन पूजा अनुष्ठीयते। ध्येयं यत् नवरात्रपर्व एतत् देव्याः दुर्गायाः नवावतारेभ्यः समर्पितमस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।